चतुर्विंशतिदशकं दशकं 24 प्रह्लादचरितम्। हिरण्याक्षे पुत्री प्रवरवपुषा देवभवता हते शोकक्रोधक्लपितधृतिः एतस्य सहजः। हिरण्यप्रारम्भः कशिपुः अमरारातिसदसि प्रतिज्ञामातेने तवखिल वधार्थं मधुरिपो। विधातारं घोरं सखलु तपसि त्वान चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तः जगदिह भवन्नायकमिदं परेक्षुन्धन्निन्द्रात् अहरत दिवं त्वाम् अगणयन्। निहन्तुं त्वां भूयः तव पदम् अवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्धितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिल भुवनान्ते च मृगयन् धियायातं मत्वा स खलु जितकाशी निववृते। ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समीत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम्। सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिः अशिक्ष चिरममुं गुरुप्रोक्तं चासौ इदमिदम् अभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेत तनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजम् अतिरस्येति अभिवदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽपि अनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽपि अहः परमात्मन्नै विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुत्यातद्गेहे किल वरुणपाशैस्तमरुणात् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं वृषान्धः प्राहैनं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलम् इति धीरोऽयम् अगदीत्। अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलित करवालोदिति सुतः अतः पश्चाद्विष्णो
न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। ॐ श्रीहरे नमः। सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।